सर्वेभ्यः धन्यवादाः। अत्र इदमिदानीं विद्युत् गता आसीत्, पुनः तस् द्वितीय मोबैल् द्वारा योजनं कृतवान् आसम्। आचार्येभ्यः प्रणामाः। अस्माकं मित्रमणयः आचार्याः नीलाब् तिवारी महाभागाः, अनन्तरं च मम अनन्तरवक्तारः विद्यन्ते। मम मित्रमणयः डॉक्टर सीताराम शर्मा महाभागाः, एवं मुंबई एवं जम्मू परिसरे विद्यमानाः सर्वेपि आचार्याः मम प्रियांसः मित्राणि, विशिष्य अत्र अन्तर्जाले ये छात्ररूपेण अत्र समागताः सन्ति, केचन छात्राः अपि न, केचन अध्यापकाः अपि अत्र भागं स्वीकृतवन्तः आभारतं। तेभ्यः सर्वेभ्यः अपि अहं प्रणामान् वितरोमि। अद्य मम विषयः अस्ति, स्लैड् शेर् कृत्वैव अहं प्रदर्शयामि। कृपया एकवारं पश्यन्तु स्लैड् शेर् आगतं न वा इति। स्लैड् आगतं वा श्रीमन्? हरि ओम्। आं महोदय संस्कृतशिक्षणे सूचना संप्रेषण प्रविधेः प्रयोगः इति विषयः विद्यते। संस्कृतशिक्षणे प्राचीनकाले अपि सूचना संप्रेषण प्रविधयः आसन् उत न इति किञ्चित् वयं चिन्तयामः। अनन्तरम् आधुनिककाले यदा सङ्गणकम् इत्यादिकं सर्वमपि आगतं, तत्पश्चात् सूचना संप्रेषण प्रविधेः स्वरूपं कथं परिवर्तितमस्ति, संस्कृतशिक्षणे सूचना संप्रेषण प्रविधेः अनुप्रयोगं वयं कथं कर्तुं शक्नुमः इति किञ्चित् भवद्भिः सह चर्चां करोमि अहं। वयं सर्वेपि जानीमः, चतुर्भिः प्रकारैः विद्योपयुक्ता भवति आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन इति। आगमकालः इत्युक्ते वयं छात्ररूपेण तत्र पठामः। स्वाध्यायकालः छात्ररूपेण स्वयं अनौपचारिकरूपेण अध्ययनं कुर्मः। प्रवचनकालः इत्युक्ते वयं पाठनं कुर्मः अध्यापकः भूत्वा। व्यवहारकालेन इत्यत्र सम्पूर्णे जीवने अस्माकं जन्मतः आरभ्य मरणपर्यन्तमपि पूर्णकालः व्यवहारकालः इति एव वयं स्वीकर्तुं शक्नुमः। तर्हि सूचना संप्रेषण प्रविधीनां प्रयोगः कुत्र भवति इत्युक्ते आगमकाले अपि भवति, स्वाध्यायकाले अपि भवति, प्रवचनकाले अपि भवति, व्यवहारकाले अपि भवति। कथमिति क्रमशः वयं गच्छामः। ततः प्राक् न्यू एजुकेशन पॉलिसी वदति, the Indian education system produces scholars like Charaka and Shushruta, Aryabhatta, Bhaskaracharya, Chanakya, Madhava, Patanjali, Panini इत्यादीनां ये अस्माकं ऋषयः सन्ति, तादृशजनानाम् उत्पत्तिः संस्कृतभाषया ये पाठयन्ति अथवा संस्कृतविश्वविद्यालयानां विशिष्य अन्य विश्वविद्यालयेषु अपि एतादृशजनानां यथा प्राचीनकाले उत्पत्तिः तादृश उत्पत्तिः कर्तव्या इति। तर्हि किं करणीयम् इत्युक्ते NEP वदति, reduce curriculum content to enhance essential learning, critical thinking। अत्र क्रिटिकल थिंकिंग विषये एव न्यू एजुकेशन पॉलिसी किञ्चित् अधिकं प्राधान्यं ददाति। तर्हि सूचना संप्रेषण प्रविधीनां विषये किञ्चित् वयम् अवगच्छामः। सूचना किं भवति, संप्रेषणं किं भवति, प्रविधिः किं भवति इति BEd छात्राः पूर्णरूपेण सम्यक् अवगच्छन्ति। अतः प्रतिदिनं ते एव शब्दाः वारं वारम् अस्माकं स्मृतिपथे आगच्छन्ति। अत्र सूचनाः
अध्यापकः कक्षायां छात्रेभ्यः ददाति, सम्प्रेषणं मेथडालजी भवति, प्रविधिः उपकरणं भवति। सूचनं मौखिकरूपेण अथवा सम्प्रेषणम् आङ्गिकादि अभिनयैः, प्रविधिः तत्र उपकरणरूपेण इति विषयत्रयं वयं स्वीकृत्य संस्कृतक्षेत्रे एतेषां प्रयोगः कथं कर्तुं शक्नुमः इति पश्यामः। प्रायः भवन्तः जानन्ति न वा, अस्माकं प्राचीनकाले अपि पूर्णरूपेण अस्माकं ये ग्रन्थाः सन्ति सम्पूर्णग्रन्थपरम्परा एव सूचनासम्प्रेषणप्रविधेः आधारेणेव निक्षिप्तमासीत्। अन्यथा वयम् इदानीं महाभाष्यं पठित्वा अथवा टीकाकाराणां यत्किमपि साहित्यस्य व्याख्यानादिकं वयं पठामः, तस्य अवगमनम् अस्माकं साध्यं न भवति। परन्तु तद् वयम् अत्यन्तं सरलतया पठामः इत्युक्ते तत्र तैः सूचनासम्प्रेषणप्रविधेः प्रयोगः सम्यक् कृतः इत्यर्थः। यत्र यत्र कथं पठनीयमिति तेषां सूचनाः आसन्, सम्प्रेषणरीत्या तैः मेथडालजी तत्र प्रयुक्तं, तथैव च यदा यदा अपेक्षितमासीत् तदा तदा तैः उपकरणानां प्रयोगः अपि प्रदर्शितः। न केवलं पुस्तकेषु, वयम् अन्यत्रापि सर्वत्रापि द्रष्टुं शक्नुमः। शिल्पशास्त्रेषु, मन्दिरेषु सर्वत्रापि तद् प्राचीन टेक्नालजी तैः उपयुक्तमेव आसीत्। यथा टीका, भाष्यं, व्याख्यानम्, उदाहरणार्थं प्रतिज्ञाहेतु उदाहरणनिगमनानि इत्यादिकं सर्वमपि तत्र साङ्केतिकशब्दानां प्रयोगत्वेन कम्युनिकेशन् प्रदर्शयितुं तैः एक मेथडालजी प्रदर्शितमासीत्। प्रतिज्ञाहेतु उदाहरण उपनयननिगमनम् इति एकं कम्युनिकेशन् टेक्नालजी भवति। कथं विषयस्य उपस्थापनं कर्तव्यमिति कम्युनिकेशन् टेक्नालजी इत्यादीनां विषये तैः एकं मेथडालजी प्रतिपादितं। तेनैव कारणेन इदानीम् अस्माकं स्वाध्यायः सम्यक् प्रचलति इति अहं चिन्तयामि। अग्रे पश्यामः। प्रायः भवन्तः जानन्ति एव, एषः अस्ति बाणस्तम्भः इति। एषः बाणस्तम्भः कुत्र अस्ति इत्युक्ते सोमनाथ क्षेत्रे विद्यते। यत्र सोमनाथ संस्कृतविश्वविद्यालयः अस्ति तत्र किञ्चित् दूरे एव निक्षिप्तमस्ति। अत्र स्तम्भस्य अधः श्लोकाः लिखिताः सन्ति। कः श्लोकः इति एकम् अत्र अहं अत्र प्रदर्शितवान् आसम्। आसमुद्रान्तदक्षिणध्रुवपर्यन्तम् अबाधित ज्योतिर्मार्गः। आसमुद्रान्तदक्षिणध्रुवपर्यन्तम् अबाधित ज्योतिर्मार्गः संस्कृते तैः लिखितमस्ति। तस्यैव तैः एकं सिम्बल् दत्तमासीत्। प्रायः बाणस्तम्भः 1500 इयर्स् बिफोर् तः तत्रैव निक्षिप्तमस्ति। 1500 इयर्स् बिफोर् एषः श्लोकः तत्र लिखितः। भवन्तः उपरि द्रष्टुं शक्नुवन्ति। भारतस्य ग्लोब् निर्माणं तैः प्रदर्शितं। ग्लोब् मध्ये भागे बाणः विद्यते। इत्युक्ते सोमनाथस्य अस्यां दिशि भवन्तः प्रयाणं कुर्वन्ति चेत् कुत्रापि भूभागः न भवति, पूर्णरूपेण जलभागः अग्रिमपर्यन्तम् आगच्छति। कुतः आरभ्य कियत्पर्यन्तम् इति बाणः तत्र प्रदर्शयति। बाणस्य एण्डिङ्ग् स्टार्टिङ्ग् भवन्तः पश्यन्ति चेत् सः भागः कः इत्यपि वयं द्रष्टुं शक्नुमः। एतदपि एकं कम्युनिकेशन् टेक्नालजी मध्ये अस्माकं भारतीयाः अतिप्राचीनकालतः अपि कुर्वन्तः आसन्। एकं तु श्लोकरूपेण अपि कृतवन्तः, अपरञ्च ते दृश्यमाध्यमेन अपि कम्युनिकेशन्स् प्रदर्शितवन्तः। अतः एतत् सर्वमपि इदानीं यत् वयं पश्यामः सिम्बालिकल् किमपि अस्ति चेत् एतत् सर्वं सिम्बालिकल् आधुनिकजनानाम् इति न चिन्तनीयम्। एतत् सर्वं प्राचीनभारते बहुधा विद्यते। अस्माकं यद् विज्ञानमासीत्, विज्ञानस्य ते कम्युनिकेशन् कर्तुं भिन्नभिन्नप्रकारान् ते दृष्टवन्तः। तादृशप्रकारेषु एकैकम् उदाहरणम् अत्र प्रदर्शयन् अस्मि। 4000 इयर्स् बिफोर् बैटरी अत्र यद् शिल्पं निर्मितमस्ति मन्दिरे तद् भवन्तः द्रष्टुं शक्नुवन्ति। प्रायः बिफोर् क्रिस्ट् एतद् लब्धमासीत्। अनन्तरम् एतस्य द्वितीयभागः अपि अपरत्र अस्माभिः मन्दिरेषु द्रष्टुं
शक्यते। एतद् कर्णाटके एकस्य मन्दिरस्य प्राङ्गणे विद्यमानं शिलाफलकं विद्यते। अत्रापि तैः अस्माकं विद्युत् यन्त्रस्य लैट् इत्यादिकरणस्य विभिन्नप्रकाराः सन्ति इति प्रायः एतद् 800 मध्ये एव 800 AD इति मन्ये। अहं तथा विशेषरूपेण वक्तुं न शक्नोमि, परन्तु बैटरी इत्यस्य निर्माणं तु 4000 इयर्स् बिफोर् एव अत्र लिखितमस्ति इति उदाहरणानि प्राप्तुं शक्नुमः। श्लोकसाहित्यं विद्यते। श्लोकसाहित्यस्य शिल्पशास्त्रमाध्यमेन तैः शिल्पानां रचना कृता। तद् प्रायः सहस्राधिकवर्षतः एव एतद् कम्युनिकेशन् टेक्नालजी अस्माकं प्रचलति। अतः कम्युनिकेशन् टेक्नालजी अथवा एतत् सर्वं नूतनमिति न चिन्तनीयम्। एतत् सर्वमपि कम्युनिकेशन् इति शब्दः नासीत् अथवा सूचना सम्प्रेषणमिति नासीत्, परन्तु परम्पराकारणेन अस्माकं विज्ञानस्य श्रवणमाध्यमेन, श्रुतिः वेदमाध्यमेन अथवा अस्माकं कलानां माध्यमेन सर्वैः सर्वत्रापि रक्षितमस्ति। ग्रन्थेषु अपि भवन्तः द्रष्टुं शक्नुवन्ति। 4 शृङ्गा त्रयोस्य पादा 2 शीर्षे 7 हस्तातु अस्य त्रिधा बद्धो वृषभोरोरवीति महादेवा मर्त्यम् आविवेश। अत्र नामाक्षात् उपसर्गनिपातानां विषये 4 शृङ्गाः। तत्र किमस्ति, सिम्बालिक् रूपेण विषयस्य सिम्बालिक् करणार्थं तैः बहुधा प्रयोगः कृतः आसीत्। एतत् सर्वं कम्युनिकेशन् मध्ये एकं भिन्नप्रकारः अस्ति। अपरञ्च जटापाठः, पदपाठः, क्रमपाठः इत्यादि सर्वम् अपि सूचना सम्प्रेषणम् उभयोः सम्मिश्रणं स्वरूपम् अस्ति इति मम अभिप्रायः विद्यते। बहुत्र अस्माकं संस्कृतसाहित्ये कथं पाठनीयं, कथं पठनीयम् इत्यादि उदाहरणानि बहुधा लभ्यन्ते। विशिष्य एकस्य ग्रन्थस्य अध्ययनं कथं कर्तव्यमिति अमरकोशकारः अमरकोशस्य आरम्भे ग्रन्थस्य अध्ययनं कथं कर्तव्यमिति सूचनाः ददाति। भवन्तः प्रायः जानन्ति न वा, चरकसंहितायां, सुश्रुतसंहितायां सर्वत्रापि तन्त्राणि इति लिखितानि भवन्ति। तन्त्रशब्दस्य प्रयोगः अस्ति। तन्त्रं किमस्ति इत्युक्ते अस्य ग्रन्थस्य अध्ययनं कथं कर्तव्यम् इति तन्त्रशब्दस्य निर्वचनेन वयम् अवगन्तुं शक्नुमः। तर्हि आधुनिक टेक्नालजी मध्ये वयम् आगच्छामश्चेत् सूचनासम्प्रेषण प्रविधिप्रकारस्य स्वरूपं कथमस्ति इत्युक्ते वर्बल् कम्युनिकेशन्, इमेज बेस्ड इंस्ट्रक्शंस चित्रात्मकं, सिंबॉलिक चिह्नात्मकं, न्यूमेरिकल संख्यात्मकं, विजुअल वर्णनात्मकं, पंक्चुएशनल इंस्ट्रक्शंस विराम चिह्नादि निर्देशनानि, प्राइमरी इंस्ट्रक्शंस अत्र प्राथमिक निर्देशनानि एवं भवितुमर्हन्ति। ग्राफिकल इंस्ट्रक्शंस अपि प्राचीनकाले अपि आसन्, अधुनापि विद्यन्ते। उदाहरणार्थं पुष्पबन्ध, पदबन्ध इति विभिन्नप्रकारक बन्धानां स्वरूपं यत्किमपि अस्ति तत्सर्वं ग्राफिकल इंस्ट्रक्शंस माध्यमेन अतिप्राचीनकला अस्ति अस्माकं। पुष्पबन्ध, पदबन्ध इति श्लोकरचनायां सर्वत्रापि विद्यते। सर्पबन्धः इत्यादि सर्वमपि ग्राफिकल इंटरप्रिटेशन्स वयं विभिन्नमन्दिरेषु द्रष्टुं शक्नुमः, शिलाफलकेषु, शास्त्रेषु च। एक्शन बेस्ड इंस्ट्रक्शंस अभिनयात्मक निर्देशनानि नाट्यशास्त्रे नृत्य भंगिमासु सर्वत्रापि वयं द्रष्टुं शक्नुमः। अदर इंस्ट्रक्शंस एतत् सर्वमपि प्राचीनकाले अपि अस्ति, आधुनिककाले अपि विद्यते। अतः पठनपाठन परम्परायां प्राचीनकालस्य शिक्षणम् आधुनिककालस्य अपेक्षया अत्यन्तम् उत्कृष्टम् आसीत्। यद्यपि वयं चिन्तयामः नूतनकाले एतावत् टेक्नालजी आगतं, परन्तु मस्तिष्कस्य अस्माकं प्रयोगः अधुना क्षीयमाणः अस्ति, परन्तु प्राचीनकाले मस्तिष्कस्य प्रयोगः अधिकरूपेण क्रियते स्म। अतः सरलरूपेण पठनार्थं विभिन्नप्रकारकाः सन्ति। कम्युनिकेशन इन्फर्मेशन टेक्नालजी विषये एकम् उदाहरणम् अहं वदामि। यत्र वर्बल इन्स्ट्रक्शन इति आगच्छति तत्र मम एकम् उदाहरणं झटिति स्मरणे आगतम् आसीत्।
मुक्तावली इति पुस्तकमस्ति। मुक्तावली इति पुस्तके कारिकावली इत्यपि अस्ति। मुक्तावली इति लेखनकारस्य आशयः कारिकावली उभयं भिन्नं नास्ति, परन्तु एकः छात्रः पञ्चाननभट्टाचार्यस्य एकः छात्रः तद् गद्यांशम् अवगन्तुं न पारयति स्म। पद्यरूपेण वाचयन्ति चेत् सम्यक् अवगच्छति, गद्यं न अवगच्छति स्म। तम् एकं छात्रं पाठयितुं तत्र पञ्चाननभट्टाचार्याः कारिकावली इति स्वरूपं निर्मितवन्तः। इत्युक्ते यत्र छात्राणाम् आवश्यकतां स्वीकृत्य प्राचीनकाले अपि श्लोकसाहित्यं, सूत्रसाहित्यं, व्याख्यासाहित्यम् इति विभिन्नप्रकारक कम्युनिकेशन्स् तैः निर्दिष्टमासीत्। अतः वयं संस्कृतक्षेत्रस्य मार्गदर्शनं स्वीकृत्य आधुनिकक्षेत्रे यद्यपि अस्माकं कक्षासु सर्वत्रापि प्रयोगः अस्ति एव, उदाहरणार्थम् 18 पुराणानां यदि स्मरणं कर्तव्यं चेत् अत्र भ्रत्रयं वचतुष्टयम् अनापलिङ्गकूस्कानि इत्यादि प्रयोगः यत्किमपि अस्ति, अनापलिङ्गकूस्कानि इति अत्र वचतुष्टयं वकाररूपेण चतुष्टयम् अस्ति। तत्र वामनपुराणं, वराहपुराणम् इति वकारस्य आरम्भरूपेण, अनापलिङ्गकूस्कानि अनापलिङ्ग अकारेण किं पुराणमस्ति, कु इति शब्देन कूर्मपुराण स्वीक्रियते इत्यादि क्रमेण प्राचीनकाले अपि अक्षरशः अपि टेक्नालजी तैः प्रयुक्तमासीत् कम्युनिकेशन् मध्ये। अतः अस्माभिः अध्यापकैः इतः परं किं करणीयम् इत्युक्ते, आधुनिककाले सर्वत्रापि अधुना कक्षायां तु अध्यापकः सूचनाः ददाति एव, परन्तु यत्र अध्यापकस्य साक्षात् प्रवेशः नास्ति तत्र अध्यापकस्य अभावे अपि वयं सूचनासम्प्रेषणप्रविधि आधारेण स्वाध्यायसामग्री इत्यस्य निर्माणं कुर्मः। स्वाध्यायसामग्र्याः प्रयोगः अस्माकं सिलेबस् इत्यस्य करिकुलं पाठनार्थं भवेत्, तेन छात्राः सम्पूर्णरूपेण अवगन्तुं पारयन्ति इति आशयेन एषः अहं चिन्तयामि वर्कशॉप इति यदस्ति तद् आचार्यैः चिन्तितमासीत्। तदर्थम् अहं परिसरनिदेशकेभ्यः आधमर्यं प्रकटयामि। अत्र संस्कृतेतर छात्राः अपि सन्ति वा इति कृपया एकवारं सूचयन्ति चेत्, जो संस्कृत बिल्कुल नहीं जानता है ऐसा कोई छात्र है क्या इस ग्रुप में? कोई भी बिल्कुल मैं संस्कृत नहीं जानता हूं सर करके ऐसा बोलने वाला छात्र? ठीक, यदि कस्यापि ततः प्रतिक्रिया नागता इत्युक्ते सर्वेपि संस्कृतम् अवगच्छन्ति इति विचिन्त्य अग्रे गच्छामि। मेरा बात आप लोग सुन पा रहे हैं ना? जी जी सर सुन पा रहे। धन्यवाद धन्यवाद। प्लीज सर। जी सर। बाहर भी लोग जुड़े हुए हैं यूट्यूब में भी। जी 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 साहब, जी साहब, धन्यवाद सर, धन्यवाद। अगर करते तो अच्छा जी, और जी। समझते लोग। मैं 4 बजे तक बिल्कुल खत्म कर दूंगा, कोई दिक्कत नहीं। क्योंकि आज मैं कुछ कम्युनिकेशंस में बहुत सारा कम्युनिकेशंस के बारे में मैं पढ़ रहा था, परंतु एक अचानक एक कम्युनिकेशन अभी मैं देखा हूँ कि पहला सत्रांत का जब खत्म होने का समय आ गया है तो एक मैसेज छोड़े थे, जो हमारा सूत्र संचालक ने एक मैसेज छोड़े हैं कि गुरुजी समय हो गया है। ये भी एक प्रकार की ऑनलाइन में कम्युनिकेशन की तरीका है करके अभी अभी जस्ट मैं उदाहरण के माध्यम से देखा था। अतः विभिन्न प्रकार का कम्युनिकेशन अथवा सूचना संप्रेषणं कथं कर्तुं शक्नुमः इति इत्युक्ते मम आशयः अस्ति, कक्षायां तु अध्यापकः कथंचित् कम्युनिकेशन करोति एव, परन्तु कक्षायाः बहिः छात्राणां कृते यद् निर्माणं कर्तव्यमस्ति पाठ्यवस्तुनः निर्माणसन्दर्भे अनिवार्यरूपेण सूचनासम्प्रेषणप्रविधेः इत्यस्य सम्यक् प्रयोगः कर्तव्यः भवति इति चिन्तयन्तु। सूचनासम्प्रेषणप्रविधेः प्रयोगसन्दर्भे प्राचीनकाले तु अस्ति एव, किं भावयेत्, कथं भावयेत्, केन भावयेत् इत्यादि उदाहरणानि तद् कम्युनिकेशन्स् मध्ये। आधुनिक टेक्नालजी मध्ये किं किम् अस्ति
उदाहरणम् इमेजेस् द्वारा अपि वयम् अस्माकं भावः यदस्ति यत्किमपि वयं वक्तुम् इच्छामः तत्र अक्षरस्य अपेक्षा न भवति, केवलं चित्रमेव तम् आशयं प्रदर्शयति। एतद् भवन्तः प्रायः अवगन्तुं शक्नुवन्ति कथम् एतद् उपयोगः कर्तव्यः इत्यस्य कुत्रापि न लिखितमस्ति, केवलं चित्रमाध्यमेन तैः लिखितमस्ति। सर्वं पैकेट् उद्घाटनीयं, जले संस्थाप्य तद् एतद् करणीयम्, अनन्तरं तद् पातव्यं, तावदेव। एतद् चित्रात्मकं निर्देशनम् अस्ति। नेक्स्ट, सिंबल बेस्ड इंस्ट्रक्शंस। हमारा जो कोई व्हाट्सएप तो सभी लोग यूज करते हैं, आप सभी, जिसमें तो बहुत प्रकार का सिंबल के माध्यम से आप लोग अपना भाव को प्रकट करते हैं। साथ ही साथ हम रास्ते में कहीं भी चलेंगे तो भी उस जगह पे हमको अलग अलग प्रकार के सिंबल्स के माध्यम से हम इंस्ट्रक्शंस प्राप्त करते हैं। एतत् सिंबल बेस्ड इंस्ट्रक्शंस, चिह्नात्मक निर्देशनानि। अनन्तरम् आगच्छति एतद् एवं क्रमेण अपि वयम् एकं सिंबल अत्र प्रदर्शयितुं शक्नुमः। संस्कृतक्षेत्रे यद् भवन्तः स्वाध्यायसामग्री इत्यस्य निर्माणं कुर्वन्ति तत्र सिम्बालिक् रूपेण उपरि अधः वामतः दक्षिणतः पृष्ठतः पुरतः एतादृश सिम्बल्स् एवं क्रमेण पाठनसन्दर्भे भवन्तः प्रयोगं कर्तुं शक्नुवन्ति। नंबरिंग सिस्टम इत्यत्र सर्वत्रापि यत् संख्यात्मकनिर्देशनानि इति उच्यन्ते। नंबर लेखनस्य विभिन्नप्रकारकम् अक्षरलेखनस्य लिपिरूपेण यत्किमपि अस्ति तत् सर्वमपि लिपिबद्धं यत्किमपि अस्ति तदपि एकम् इन्स्ट्रक्षनल टेक्नोलॉजी। किमर्थमिति अग्रे अहम् एकम् उदाहरणमाध्यमेन प्रदर्शयामि। एतत् सर्वं लिपि अपि कम्युनिकेशन मध्ये एकं प्रविधिः भवति इति, कथं भवति इति वयम् अवगन्तुं शक्नुमः। यत्र अस्माकं लिपेः ज्ञानं न भवति तत्र लिपिज्ञानं कथं स्वीकरणीयम् इति आशयः एव तस्य प्रधानः विद्यते। विजुवल् कलर्स् अपि भवन्तः एकं सिम्बालिक् रूपेण प्राप्तुं शक्नुवन्ति। उदाहरणार्थम् एकं पैकेट् उपरि ग्रीन् कलर् सिम्बल् अस्ति चेत् एतद् वेजिटेरियन् जनानां कृते इति, रेड् कलर् सिम्बल् अस्ति चेत् एतद् नान् वेज् जनानां कृते इति। तदेव ग्रीन् अण्ड् रेड् मार्गे भवति चेत् तदेकं सिम्बल् भवति जनानां कृते गमनस्य आगमनस्य। एतत् सर्वं रैल् जनानां कृते अपि रेड् सिग्नल् भवति अथवा ग्रीन् सिग्नल् भवति, तदनुगुणं रैल् यानम् अपि चलति। एतदपि कम्युनिकेशन टेक्नोलॉजी मध्ये एकं विजुवल् कलर्स् उपयुज्य अपि एकं कम्युनिकेशन वयं कारयितुं शक्नुमः। अपरञ्च विरामचिह्नादि निदर्शनानि अपि कम्युनिकेशन टेक्नोलॉजी मध्ये प्रधानपात्रं वहन्ति। Sometimes it is better to bunk a class and enjoy with friends, because now when I look back अत्र सर्वत्रापि वाक्यस्य कथम् उच्चारणं कर्तव्यम् इति भवन्तः अवगन्तुं शक्नुवन्ति। कदाचित् तादृश उदाहरणानि बहूनि अस्माकं सन्ति। यदा मम गुरवः कथयन्ति स्म गणेशस्य नामान्तरेषु कन्दर्पदर्पकोनङ्गः इति उच्यते। विनायकस्य कन्दर्पदर्पकोनङ्गः इति प्रयोगः कुर्वन्ति स्म प्राचीनकाले छात्राः। कन्दर्पदर्पकोनङ्गः इति प्रयोगं कुर्वन्ति स्म। कस्य इत्युक्ते कन्दर्पः इत्युक्ते मन्मथस्य नामान्तराणि विद्यन्ते, तत्र कोनङ्गः इति प्रयोगः अस्ति। अरे कोनङ्गः इति कथम् इति केचन चिन्तयन्ति स्म। तदानीं कन्दर्पदर्पकः अनङ्गः इति लेखनीयमासीत्। कः अनङ्गः इत्यत्र सन्धि कृते सति कोनङ्गः इति पदं भवति, परन्तु छात्रः अनवधानेन कन्दर्पदर्पकोनङ्गः इति पठति स्म। कोनङ्गः इत्युक्ते मन्मथः इति वदति स्म। तथा अत्र न भवेत्। यत्र विरामचिह्नादिकं सर्वं कथं दातव्यं केन प्रकारेण इति विचिन्त्य अस्माभिः लेखनीयं भवति। कदाचित् एतादृश सिम्बल्स् अपि अत्र बालिकाः अवगच्छन्ति सम्यक्। फेर् एण्ड् लव्ली इत्यादिकम् एड् दृष्ट्वा एव झटिति एतादृशं वस्तु स्वीकरणं कुर्वन्ति। यदा मार्केट् प्रति गच्छन्ति एतादृशमेकं फेर् एण्ड् लव्ली उपरि तत्र बिफोर् आफ्टर् इति किमपि लिखितमस्ति चेत् तद् केवलं सिम्बल् दृष्ट्वा एव तस्य वस्तुनः क्रयणं कुर्वन्ति स्म। एतदपि एकं कम्युनिकेशन्स् मध्ये टेक्नालजी अस्ति तेषाम्।
यत्र इम्पार्टेण्ट् इति लेखनीयम् IMP इति शार्ट् मार्क् क्रियते, स्टार् सिम्बल्स् यत्र प्रधानमिति वक्तव्यं तत्र स्टार् सिम्बल्स् क्रियते, यत्र आवश्यकं तत्र टिक् मार्क् क्रियते इत्यादि सर्वम् अपि अस्माकम् एकम् इण्टर्प्रिटेशन् अस्ति। आधुनिककाले टेक्नालजी आगतम् इत्यतः ग्राफिकल् इन्स्ट्रक्षन्स् अपि भवन्तः दातुं शक्नुवन्ति, यत्र स्टडी प्रोग्रेस् इत्यस्य स्टडी चलति इति, क्लीनिंग चलति इत्यत्र सामान्यरूपेण एकं सिम्बल् दातुं शक्नुमः। उदाहरणार्थं मैथमेटिक्स् मध्ये सांख्यिकीय पद्धतयः अपि विद्यन्ते, योगासनानां प्रयोगसन्दर्भे अपि एक्शन बेस्ड इन्स्ट्रक्षन्स् किं करोति इत्यस्य केवलं एतादृशम् एकं सिम्बल् सः प्रेषयति, तेन अवगन्तुं यो खादति वा इति वयम् अवगन्तुं शक्नुमः। अत्र निद्रां करोति इत्यस्यापि सिम्बल्, एवं क्रमेण विभिन्नप्रकारक सिम्बल्स् इत्युक्ते सर्वदा भाषणं पठनमेव नास्ति, सिम्बल् अपि कम्युनिकेशन् ददाति इति एकैकम् उदाहरणम् अत्र अस्ति। पार्श्वे एका कथा अपि अत्र लिखिता अस्ति, यदा भवन्तः द्रष्टुं शक्नुवन्ति। द्वे महिले एकत्र उपविश्य भाषणं कुरुतः, प्रथमं पक्षिः आगच्छति, एकं तत्र काष्ठं स्थापयति। एवमेव च यदा द्वे महिले एकत्र उपविश्य भाषणं कुरुतः समयस्य अवधानं न स्थापयन्ति, यथा वयम् अध्यापकाः पाठनं कुर्मश्चेत् अस्माकं समयस्य अवधानं न भवति, सर्वदा पाठने एव भवति। तेन तत्र पक्षिः बालान् अपि स्थापयति, बालाः अपि उड्डयन्ति स्म, तावत्पर्यन्तमपि तथैव अस्ति इति सम्पूर्णकथायाः चित्रणं केवलं चित्रमाध्यमेन तैः कृतमस्ति। अतः छात्राणां कृते वयं यदा संस्कृत पाठ्यांशस्य सेल्फ लर्निंग मेटीरियल्स् वयं निर्माणं कुर्मः, तत्र एतादृशचित्राणि अत्यन्तं सहायकानि भवन्ति। वयं संस्कृतेन यद् वक्तुम् इच्छामः तदपेक्षया अपि चित्राणि कथामाध्यमेन अथवा वस्तुमाध्यमेन सिम्बालिक् माध्यमेन अवगमनं कारयन्ति। अतः सेल्फ लर्निंग मेटीरियल भवन्तः यदा कदापि निर्माणं कुर्वन्ति, सेल्फ लर्निंग मेटीरियल मध्ये एतादृश सिम्बल्स्, चित्राणि, तादृश विभिन्न प्रकारक प्रयोगाणां तत्र करणं, तादृश निर्देशानां प्रदानं केवलं लिखितरूप निर्देशमेव मास्तु, तत्र विभिन्न प्रकारक निर्देशनं भवतु इति अहं चिन्तयामि। तदेव रैटिंग इत्यस्य पुनः कथनस्य अपेक्षा नास्ति। अस्तु, तर्हि इदानीं छात्राणां मस्तिष्कं लर्निंग मध्ये कथं करोति इति किञ्चित् वयम् अवगच्छामः। अत्र विद्यमानेषु कस्यापि एकस्य कृपया अनम्यूट् कुर्वन्तु, तस्य नाम वदतु, केनापि कोऽपि एकः। मैं जो आप लोगों की प्रयोग बताऊंगा, जस्ट आप लोग मेरे इंस्ट्रक्शंस फॉलो करते हुए स्लाइड्स में आप लोग एक सहयोग करके मुझे पढ़ेंगे। इधर कोई भी वॉलंटियरली चाहिए मुझे, कोई भी छात्र अपना अनम्यूट करिए, नाम बताइए मुझे। अहम विजेंद्र महोदय। थोड़ा जोर से बोलिए। आशीष शुक्ला। आशीष शुक्ला। आशीष शुक्ला। आशीष शुक्ला केवलं सह एव अनम्यूट करोति, अन्य जनाः म्यूट कुर्वन्तु कृपया। केवल आशीष शुक्ला अनम्यूट करिए। आशीष शुक्ला, अभी जो स्लाइड्स आपको दिखेंगे, आप हिंदी क्षेत्र से हो या कहाँ से हो? मध्य प्रदेश से हूँ। मध्य प्रदेश। हिंदी समझते हो ना? हिंदी समझते हो? मध्य प्रदेश सतना। जी जी। मेरा प्रश्न समाधान सुन लीजिए। हिंदी समझते हो? यस जी। जी। अभी जो स्लाइड्स आपको दिखेंगे, एक एक करके मैं स्लाइड्स थोड़ा जल्दी जल्दी निकाल देता हूं। उस स्लाइड्स में क्या वर्ड्स लिखा है, इंग्लिश वर्ड्स है उस जगह पे। आप इंग्लिश पढ़ सकते हो ना, छोटे छोटे शब्द? जी जी। हाँ, ओके। आप एक एक उच्चारण कर देना, ठीक है ना? मैं थोड़ा स्लाइड्स थोड़ा जल्दी जल्दी निकालता हूँ। 4-5 स्लाइड है, 4-5 स्लाइड जो लिखा है उसको आपको जल्दी जल्दी बोलना है। तैयार हो? जी। हाँ, अभी क्या लिखा है पढ़ लीजिए। रीडिंग एस ए साइकोलॉजिकल प्रोसेस लेसन 3। जी, नेक्स्ट स्लाइड। स्कूल क्लियर, बस स्टॉप, पुलिस, फ्रेश वेजिटेबल जूस। ये भाषा नहीं समझ पाएंगे। वेरी गुड, तेलुगु है सर। वेरी गुड। हाँ, धन्यवाद जी। आप थोड़ा एक बार म्यूट कर दीजिए जी। हाँ,
एतद् किमर्थं प्रयोगः इत्युक्ते छात्राः किञ्चित् इदानीं सम्यक् अवगन्तुं शक्नुवन्ति। सूचनासम्प्रेषणेषु कीदृशरूपेण अस्माकं मस्तिष्कम् अवगच्छति इति एकम् उदाहरणम् अत्र प्रदर्शयितुम् एतद् प्रयोगः। स्कूल स्पेलिंग किमस्ति SCHOOL स्कूल, परन्तु स्पेलिंग अत्र मिस्टेक् विद्यते, तथापि तेन पठितमस्ति स्कूल इति। द्वितीयं तेन कीर् क्लीप्, वस्तुतः किमस्ति तत्र स्पेलिंग CLER भवेत्, परन्तु क्लीप् इति शब्दस्य क्लिप बस सो मुरली जी अनम्यूट हो गए हैं। म्यूट जाता है महोदय। म्यूट हो गए हैं, अनम्यूट कर लीजिए। मुरली मुरली सर, सर आप अनम्यूट कीजिए, म्यूट हो गए। जी अभी सुनाई पड़ रहे हैं क्या? जी जी इसी के लिए आम श्रूयते। अस्तु, अभी स्लाइड शेयर हो रही है? जी हाँ जी। स्लाइड्स दिख रहे हैं क्या आपको? जी गुरुजी दिख रही है। जी दृश्यते। देख लीजिए, स्कूल शब्द का प्रयोग में गलती था, फिर भी आप लोगों ने पढ़ लिया है कि यह स्कूल है। SCHOOL के जगह पे HHCOOL, फिर भी हमारा मस्तिष्क इसको क्लियरली पढ़ लिया था। जिस जगह पे क्लियर शब्द को लिखना था CLEAP लिखा है, तो भी क्लियर शब्द का उसने प्रयोग किया। STOP स्टॉप, परंतु SOTP लिखा है, फिर भी आपने बताया है कि बस स्टॉप करके लिखा है, पढ़ लिया है। पुलिस POLICE आईकार नहीं था, फिर भी आप लोगों ने पुलिस करके पढ़ लिया है इसको। वेजिटेबल स्पेलिंग गलत है, VE होना चाहिए था, VISATABLE वेजिटेबल, फिर भी हमने वेजिटेबल करके इसका अच्छे से इसको पढ़ लिया है। जिस जगह पे मैं जो वर्डिंग्स लिखा हूं, इस जगह पे आपको लिपि की नॉलेज नहीं है, इसी वजह से आपने बताया कि सर मैं पढ़ नहीं सकता हूं। अतः एतद् कम्युनिकेशन्स मध्ये भवन्तः अवगन्तुं शक्नुवन्ति। मैं पहले ही आपको बताया था, लिपि भी एक जगह पे कम्युनिकेशन बनती है। इस जगह पे लिपि का नॉलेज नहीं है, हमको कम्युनिकेशन बिल्कुल नहीं हो पा रहा है। अतः लिपि ही अपि एकं कम्युनिकेशन टेक्नोलॉजी मध्ये आधारभूतः भवति। यदि भवन्तः क्लासरूम मध्ये बोर्ड ऊपर लिखन्ति, यदि सम्यक् लिखन्ति छात्राः अवगन्तुं पारयन्ति, यदि सम्यक् न लिखन्ति तर्हि छात्राः अवगन्तुं न पारयन्ति। तथैव च अस्माकं सेल्फ लर्निंग मटीरियल मध्ये अपि एतादृश विषयाणाम् अवधानं दातव्यं भवति। यदि वयं मिस्टेक् लिखामश्चेदपि मस्तिष्कम् अवगच्छति। किमर्थम् अवगच्छति इत्युक्ते तत्र पार्श्वे विद्यमानानां विभिन्न प्रकारकाणां वस्तुजातं दृष्ट्वा, केवलम् अत्र वेजिटेबल अन्यत् सर्वमपि दृष्ट्वा, यद्यपि वेजिटेबल इति शब्दस्य स्पेल्लिंग दोषपूर्णमस्ति चेत् अपि छात्राः सम्यक् अवगन्तुं शक्नुवन्ति। अत्र पोलीस् व्यान् दृष्ट्वा एव एतद् पोलीस् इति वक्तुं शक्नुवन्ति। बस् इति शब्देन सह साहचर्येण स्टाप् इति शब्दस्यापि भवन्तः अवगमनं कृतवन्तः। एतदेव मस्तिष्कस्य प्रकारः भवति। मस्तिष्के वयं पंक्चुएशन्स् यद्वयं लिखामः, अस्माकम् अक्षिपुरतः तत् सर्वमपि स्वयं मस्तिष्के अवगन्तुं विभिन्न प्रकारक लेफ्ट ब्रेन राइट ब्रेन ट्रेनिंग्स् इति उच्यन्ते। तत्र एतादृशं सर्वमपि अस्ति। प्रायः सर्वेपि एकवारम् अत्र पठन्तु किं किं लिखितमस्ति इति। अत्र लेखने भवन्तः प्रायः दृष्टवन्तः स्युः। भवतां लेफ्ट ब्रेन केवलं कलर्स् इत्यस्य रीडिंग करोति, राइट ब्रेन अक्षराणां रीडिंग करोति। तद् किञ्चित् ट्रेनिंग अनन्तरं भवन्तः ज्ञातुं प्रभवन्ति। अत्र विभिन्न प्रकारक सीरीस् विद्यन्ते। समयाभावात् अहं किञ्चित् जम्प् करोमि। रीडिंग टेक्नोलॉजी मध्ये
एतत् सम्पूर्णरूपेण आधुनिक टेक्नालजि अत्र कम्युनिकेशन्स् मध्ये अस्ति। तत्सर्वं परित्यज्य अहं किञ्चित् अग्रे गच्छामि। अस्माकं कम्युनिकेशन् टेक्नालजि मध्ये व्याकरणे अपि तैः उक्तमासीत्, नवर्णव्यतिरेकेण पदम् अन्यच्च विद्यते, वाक्यं वर्णपदाभ्याञ्च व्यतिरेकं न किञ्चन। पदेन वर्णा विद्यन्ते वर्णेष्ववयवान् च, वाक्यात् पदानाम् आत्यन्तं प्रविभेदो न कश्चन। नवर्णव्यतिरेकेण पदम् अन्यत्र अन्यच्च विद्यते। वर्ण व्यतिरेक से STOP स्टॉप लिखना था, SOTP लिखा है, फिर भी पद कहीं भी नहीं गया है, हमारा मस्तिष्क पढ़ लिया। वाक्यम वर्ण पदाभ्यांच व्यतिरेकम न किंचना। वाक्य जब बनता है उस जगह पे अक्षरों के अलावा और शब्दों के अलावा कोई भी हम अच्छे से पढ़ सकते हैं, क्योंकि जिस जगह पे वेजिटेबल शब्द था वो वेजिटेबल को आप देखते हो या पूर्ण रूप से कर दिया है। बस शब्द के साहचर्य से स्टॉप शब्द गलत होता है तो भी मस्तिष्क पढ़ लिया है। यही हमारा रीडिंग टेक्नोलॉजी कह रहा है। इस टेक्नोलॉजी को हम लेते हुए हमारा सेल्फ लर्निंग मटेरियल्स की हम लेखन शुरुआत करेंगे, जिसमें हमारा पढ़ने के लिए वाचन प्रवाह भी हो, जो लर्निंग मटेरियल्स में पदवर्ण संबद्ध वाचन दोष बिल्कुल ऑलमोस्ट ना हो, इस प्रकार के हमारा मटेरियल्स की प्रिपरेशन करेंगे। और चिन्ह संबंधित दोष भी नहीं होना है, उधर सिंबल अलग होगा हम अलग दिखाएंगे, वो भी नहीं होना चाहिए। यदि क्लासरूम कम्युनिकेशन की बात आती है, यत्र क्लासरूम कम्युनिकेशन विषयः भवति तत्र माधुर्यम् अक्षरव्यक्तिः पदच्छेदस्तु सुस्वरः धैर्यं लयसमर्थञ्च षडेशे पाठका गुणाः इति अध्यापकत्वेन अस्माभिः अवश्यं माधुर्यम् अक्षराणाम् अभिव्यक्तिः स्फुटं भवेत्, पदच्छेदः सुस्वरः धैर्यं लयसामर्थ्यम् इत्यादि क्रमेण सर्वम् अपि गीति शीघ्री शिरः कम्पी यथा लिखितपाठकः अनर्थज्ञो अल्पकण्ठश्च षडेथे पाठकादमाः इति अध्यापकः एतादृशविवरणं स्वीकृत्य अभिव्यक्तौ कदापि दोषः न आचरितव्यः इति अहं वदामि। एतत् सम्पूर्णं क्लास् केवलं भवतां किमर्थम् इत्युक्ते सेल्फ लर्निंग मटेरियल निर्माण संदर्भे अवधेयाः अंशाः औनपुण्येन कथयामि। ये सभी अभी तक जितना भी मैं आपको बोल रहा हूं, ये सभी जो है सेल्फ लर्निंग मटेरियल करते समय आप लोग बच्चों को कम्युनिकेशंस कराते समय बहुत प्रकार की आप टेक्नोलॉजी का प्रयोग कर सकते हैं। चलिए, अभी सेल्फ लर्निंग मटेरियल की जब बात आती है तो क्या क्या कम्युनिकेशन टेक्नोलॉजी में हमारे साथ देने वाला है। अत्र अंतर्जाल शिक्षणस्य इतिहासं वयं पठामश्चेत् यूट्यूब इत्यादिकम् आधुनिककालतः मोबाइल पर्यन्तं इंटरैक्टिव मोड आगतमस्ति। आधुनिककाले ब्रिंग युवर डिवाइस, ई पोर्टफोलियो, फ्लिप्ड क्लासरूम, वर्चुअल लर्निंग एनवायरनमेंट्स, तथैव च पर्सनल लर्निंग, इंटरैक्टिव व्हाइट बोर्ड्स, एतत् सर्वमपि कम्युनिकेशन टेक्नोलॉजी मध्ये नूतनतया आविर्भूत टेक्नोलॉजीस् विद्यन्ते। एतस्य किञ्चित् विवरणं कृत्वा वयम् अग्रे गच्छामः। ई पोर्टफोलियो लर्निंग इत्युक्ते अन्तर्जालमाध्यमेन यथा वयं पठनं कुर्मः तत्र किं किं कथं सोपानक्रमेण तस्य स्थापनं भवेत्। प्रथमं प्लानिंग भवेत्, अनन्तरं कलेक्शनिंग, अनन्तरं असेसिंग, नेक्स्ट कनेक्ट, अन्तिमे रिफ्लेक्शन। तदेव इतः प्राग् अस्माकं नीलाभ तिवारी महोदयः अपि उक्तवन्तः कथं सोपानेन एतद् गच्छति। ब्लूम्स् टैक्सोनॉमी मध्ये अपि यद् तेन रङ्गत्रयम् उक्तमस्ति, यत्र भावात्मकपक्षः, मनोगत्यात्मकपक्षः, तत् सर्वम् अपि ई पोर्टफोलियो मध्ये लर्निंग मध्ये तद् मेटीरियल कथं निर्मातव्यम् इत्यत्रैव तद् अत्यन्तं साहाय्यम् आचरति। नेक्स्ट फ्लिप्ड क्लासरूम इति नूतन टेक्नोलॉजी आगतमस्ति। प्रायः भवन्तः जानन्ति एव। फ्लिप्ड क्लासरूम मध्ये अध्यापकः प्रागेव कतिपय एकं वीडियो निर्माणं करोति। श्वः यद् पाठ्यमानः अंशः अस्ति तमेव अंशं प्राक्तनकाले वीडियो रूपेण सह
छात्रेभ्यः ददाति, छात्राः तद् वीडियो पठित्वा कक्षां प्रति आगच्छन्ति, तत्पश्चात् प्रश्नमाध्यमेन अथवा इतोपि तत्र विषयस्य स्पष्टताम् अध्यापकः कारयति। तेन किं भवति, क्लास् रूम् मध्ये अपि तस्य लर्निङ्ग् भवति, गृहे अपि लर्निङ्ग् भवति। अतः यत्र फ्लिप्ड क्लास् रूम् मध्ये भवन्तः प्राक्तनं यद् वीडियो निर्माणं कुर्वन्ति, तत्र वीडियो निर्माणे अवश्यं भवन्तः सूचना सम्प्रेषणानां प्रयोगं भवन्तः कर्तुं शक्नुवन्ति। वर्चुवल् लर्निङ्ग् एन्विरान्मेण्ट् VLE इति उच्यते। वर्चुवल् लर्निङ्ग् एन्विरान्मेण्ट् मध्ये मूडल् इति एकः शब्दः प्रयुज्यते। मूडल् इति शब्दस्य वेब्कास्ट् द्वारा फ्रंट एयर अथवा यूट्यूब मध्ये अस्माकं विद्यते, तेन माध्यमेन भवन्तः टीचर क्रिएट एंड शेयर देयर प्रेजेंटेशन हैंडआउट्स वीडियोस एंड वेब लिंक माध्यमेन अध्यापकः तत्सर्वं शेयर करोति। टूल्स ऑफ इलेक्ट्रॉनिक कम्युनिकेशन आर ईमेल, डिस्कशन फॉर्म्स एंड चार्ट्स। अत्र ईमेल द्वारा भवन्तः छात्रेभ्यः एतद् प्रेषयितुं शक्नुवन्ति अथवा वाट्सअप द्वारा अपि एतत् सर्वं प्रेषयितुं शक्नुवन्ति। कोर्स इज प्रेजेंटेड स्टेप वाइज अलोंग विथ असाइनमेंट्स। यत्किमपि कोर्स निर्माणं भवन्तः कुर्वन्ति तत्र स्टेप्स भवेयुः। यद् प्रतिमानस्य निर्माणं कथं कर्तव्यमिति उक्तमस्ति, प्रतिमाननिर्माणानुगुणं भवन्तः मूडल्स् निर्माणं कर्तुं शक्नुवन्ति। यदि समयः अस्ति चेत् एकं मॉड्यूल् कथं निर्माणं कर्तव्यमिति तदपि अहं प्रदर्शयामि भवतां कृते। अन्तर्जालमाध्यमेन ब्लॉग्स, स्कैप, ट्विटर एतत् सर्वमपि सोशल मीडिया मध्ये एकं कम्युनिकेशन मध्ये एकम् आधारभूत स्रोतसः विद्यन्ते। प्रविधयः भवितुम् अर्हन्ति। यदि क्लासरूम मध्ये इंटरेक्टिव व्हाइट बोर्ड द्वारा भवन्तः कर्तुं शक्नुवन्ति। क्लासरूम टेक्नोलॉजी गवर्नमेंट मध्ये सर्वत्रापि स्वयं मूक्स मध्ये भवन्तः द्रष्टुं शक्नुवन्ति। ऑनलाइन कोर्सेस 2867 प्रायः एतद् नंबर किञ्चित् ओल्ड अस्ति। नूतनं यत्किमपि अस्ति 2954 इति नूतनतया आगतमस्ति। एतद् स्लाइड निर्माणसन्दर्भे किञ्चित् ओल्ड कोर्स आसीत्। यूजी पीजी मूक्स नॉन टेक्नोलॉजी प्लेटफॉर्म द्वारा अपि भवन्तः द्रष्टुं शक्नुवन्ति। विभिन्न प्रकार भवताम् अध्यापकाः मूक्स द्वारा पाठयन्ति अथवा यूट्यूब मध्ये तद् वीडियोस् स्थापयन्ति भवन्तां लर्निंग कृते। एतत् सर्वमपि एकं माध्यमम् अस्ति। तथा भवन्तः माध्यमानां प्रयोगं कर्तुं शक्नुवन्ति। ईपीजी पाठशाला मध्ये 23,000 मॉड्यूल्स विद्यन्ते। कृपया भवन्तः एकवारं द्रष्टुं शक्नुवन्ति। ई कंटेंट कोर्स वर्क इन यूजीसी कोर्स 87 कोर्सेस विद्यन्ते। 24,000 नियर अबाउट ई कंटेंट्स तत्र प्राप्तुं शक्नुमः। स्वयं प्रभा मध्ये 32 चैनल्स विद्यन्ते। ई यंत्र इति एकम् अस्ति। ई यंत्र इत्यत्र इंजीनियरिंग स्टूडेंट्स वर्कशॉप बेस्ड एजुकेशन थ्रू ऑनलाइन रोबोटिक मल्टी डिसिप्लिनरी इंजीनियरिंग प्रोजेक्ट्स एंड ई लैब्स। अत्र एकं किञ्चित् विवरणं कर्तुम् अहम् इच्छामि। यदा भवन्तः स्वयं पोर्टल प्रति गच्छन्ति तत्र ई यंत्र मध्ये भवन्तः गच्छन्तु। तत्र संस्कृत माध्यमेन एप्स निर्माणं, संस्कृत माध्यमेन अन्तर्जालस्य निर्माणं कथं भवति इति संस्कृत भाषया विद्यन्ते। बहु सरलतया सरल संस्कृत भाषया एप्स निर्माणम् अथवा एकं प्लेटफॉर्म निर्माणं कथं भवितुमर्हति इति। अन्यथा मोबाइल रिपेयरिंग कथं कर्तुं शक्यते, टीवी रिपेयरिंग कथं कर्तुं शक्यते, कंप्यूटर रिपेयरिंग कथं कर्तुं शक्यते इत्यादि सर्वमपि तत्र संस्कृत माध्यमेन वर्तन्ते इति कृपया एकवारं स्वयं पोर्टल मध्ये गत्वा पश्यन्तु भवन्तः। प्रायः संस्कृतस्य तत्र 1000 वीडियोस् विद्यन्ते। कृपया एकवारं संस्कृत टेक्नोलॉजी द्वारा तद् द्रष्टुं प्रयत्नं कुर्वन्तु। ECS UGC यूट्यूब चैनल्स विद्यन्ते। नेशनल डिजिटल लाइब्रेरी सन्ति। 3.8 crore बुक्स नेशनल डिजिटल लाइब्रेरी प्लेटफॉर्म मध्ये सन्ति। शोधगंगा मध्ये 2,60,000 PhDs वर्तन्ते। ई सिंधु इत्यत्र 15,000 crore जर्नल्स विद्यन्ते। विद्वान इति UGC द्वारा सर्वकार पक्षतः विद्वान इति एकं डेटाबेस अस्ति। तत्र संपूर्णे विश्वे एव संस्कृत विदुषाम् अनन्तरम् अन्येषां च तत्र इदानीं डेटा सङ्कलनमस्ति। कृपया भवन्तः अपि तत्र डेटा भवतां स्थापयन्तु। वर्चुवल लैब्स इति 10,000 लैब्स अत्र
IIT मुम्बै इत्यादि द्वारा सर्वमपि स्थापितमस्ति। एतत् सर्वम् ई-सोर्सेस् भवन्तः एकवारं द्रष्टुं शक्नुवन्ति। एतद् ब्लेण्डेड् टेक्नालजी निर्माणसन्दर्भे इतोपि 5 निमेषाः सन्ति। अत्र ब्लेण्डेड् लर्निङ्ग्, फ्लिप्ड् लर्निङ्ग्, ई लर्निङ्ग् इति विषयत्रयमपि भवताम् आधुनिक टेक्नालजी मध्ये आगच्छति। विशिष्य स्क्रीन् कास्ट् अत्र यत्किमपि अहं प्रदर्शयामि तद् कृपया भवन्तः नोट् कर्तुं शक्नुवन्ति। स्क्रीन् कास्टोमेटिक्, कैम स्टूडियो, प्रेजेंटेशन ट्यूब, एक्टिव प्रेजेंटर इत्यादि माध्यमेन भवन्तः मूक्स् इत्यस्य निर्माणं कर्तुं शक्नुवन्ति। विभिन्न प्रकारक वीडियोस् निर्माणं भवन्तः अनेन माध्यमेन कर्तुं शक्नुवन्ति। स्क्रीन् कास्टिफै इति उच्यते। स्क्रीन् कास्टोमेटिक् इत्यस्य कथं प्रयोगः इति एकं लिङ्क् अहं ददामि, तत्र भवन्तः द्रष्टुं शक्नुवन्ति। एतत् सर्वं वीडियो निर्माणं कृत्वा कुत्र स्थापनीयम् इत्युक्ते वीडियो निर्माण अनन्तरं फेस्बुक मध्ये स्थापयितुं शक्नुवन्ति, इन्स्टाग्राम मध्ये, यूट्यूब, ब्लॉगर, टीचर ट्यूब, विमियो, ट्विटर, प्रिंटरेस्ट इत्यादि क्रमेण विभिन्न प्रकारक प्लेटफॉर्म्स सन्ति। तत्र भवन्तः भवतां वीडियोस् स्थापयितुं शक्नुवन्ति। यूट्यूब इत्यादिकं सर्वमपि अनपेड चैनल्स विद्यन्ते, अतः तत्र धनराशेः अपेक्षा नास्ति। फेसबुक इत्यादिकं सर्वं भवन्तः प्रतिदिनं यूस् कुर्वन्ति एव। यदि ऑनलाइन क्लासेस मध्ये किं किं कर्तुं शक्यते इत्यादि सर्वमपि अस्ति। समयाभावात् किञ्चित् अहम् अग्रे गच्छामि। वस्तुतः अस्माभिः किं क्रियते, कम्युनिकेशन टेक्नोलॉजी इत्यस्य अन्यैः यत्किमपि कृतमस्ति तदेव अस्माभिः साक्षात् संस्थाप्यते। कृपया तादृशं भवन्तः एतद् मा कुर्वन्तु। भवन्तः स्वयं निर्माणं कर्तुं प्रयत्नं कुर्वन्तु। ऑनलाइन क्लासेस मध्ये एतादृश बाधाः भवन्ति। छात्राणां पोजिशन् कीदृशमस्ति अहं तु छात्रान् द्रष्टुं न शक्नोमि, अतः एतादृश पोजिशन् मध्ये भवन्तः सर्वेपि एतत् सर्वं शृण्वन्ति इति वयम् अवगच्छामः। भवन्तः अत्र यद्यपि कंप्यूटर मध्ये वा फोन उपरि उपविष्टवन्तः, तथापि भवतां पोजिशन् कीदृशमस्ति इति चित्रमेव अत्र प्रदर्शयति। अनन्तरं भवन्तः प्रतिदिनमपि कम्युनिकेशन मध्ये एव भवेत् इति नास्ति, यतः क्लासरूम अपि भवेत्। सम्पूर्णरूपेण वयं टेक्नालजी उपरि आधारमपि न भवामः। अन्ये च विभिन्नप्रकारक समस्याः अत्र प्रदर्शिताः एव सन्ति। समस्यानां दृष्ट्या अस्माकं कक्षा क्लासरूम एतादृशमस्ति। विभिन्नप्रकारक छात्राः अस्माकं समीपे विद्यन्ते, परन्तु अस्माकं लक्ष्यं सर्वेषां कृते पाठनीयं। परन्तु सर्वेषां कृते एकरूपेण पाठनार्थं प्रयत्नं कुर्वन्तु। सर्वेषां कृते एकमेव लक्ष्यं दानं मास्तु। उदाहरणार्थम् अत्र पश्यन्तु, विभिन्नप्रकारक जन्तवः सन्ति। सर्वेषां कृते एकमेव एग्जामिनेशन् प्रकारः, भवन्तः सर्वेपि ट्री इत्यस्य अधिरोहणं कुर्वन्तु इति। मत्स्यः कथं वा ट्री इत्यस्य अधिरोहणं कर्तुं शक्नोति। अतः विभिन्नप्रकारक बालानां मस्तिष्कं वयम् अवगच्छामः, तत्पश्चादेव कम्युनिकेशन वयं कर्तुं शक्नुमः। विभिन्नप्रकारक छात्राः, विभिन्नप्रकारक बुद्धिमन्ताः छात्राः भवन्ति। केन प्रकारेण सह ते सर्वेपि अवगन्तुं शक्नुवन्ति इति अस्माभिः ज्ञातव्यं। तेन सङ्गणकसहकृत प्रतिमानानां निर्माणं कर्तव्यम्। एतत् सम्पूर्ण कक्षा किमर्थम् इत्युक्ते, भवन्तः सङ्गणकसहकृत प्रतिमानानां निर्माणसन्दर्भे कम्युनिकेशन्स् कीदृशरूपेण स्थापयितुं शक्नुवन्ति इत्युक्ते वर्बल कम्युनिकेशन्स्, सिम्बल कम्युनिकेशन्स्, न्यूमरिकल कम्युनिकेशन्स्, अनन्तरं चित्रमाध्यमेन कम्युनिकेशन्स् भवन्तः स्थापयितुं शक्नुवन्ति इति एव प्रधानः आशयः। अनेन माध्यमेन एकम् उदाहरणम् अत्र अहं प्रदर्शयामि। क्लेवर हैंड्स इति वेल्हेल्म् आस्टन् महोदयः किं कृतवान्, एकस्य अश्वस्य कृते मैथमेटिक्स पाठितवान्। अश्वः प्लस माइनस इंटू डिवाइडेड बाय इति सर्वमपि अश्वः अधीतवान्। प्रायः 77 डिवाइडेड बाय 7 कियत् भवति इति कथने सति झटिति तत्र गत्वा अश्वः प्रदर्शयति स्म 11 इति। तादृशक्रमेण अश्वस्य कृते सः इंटू डिवाइडेड बाय प्लस माइनस सर्वमपि पाठितवान् चेत् वयं सर्वेपि अध्यापकाः बुद्धिमत्ताः छात्राः भवन्ति। तेभ्यः पाठनं तु कठिनं तु न भवति।
अतः अग्रिमे एतादृश टेक्नालजी 5G टेक्नालजी आगच्छति, 52 वेबिनार टेक्नालजीस् इति नूतनतया आगच्छन्ति, निर्माणं प्रचलति, भारतदेशस्य स्वयं प्लेटफार्म निर्माणं प्रचलति। इन्स्टेड ऑफ यूट्यूब इंडियन्स मूडल इति प्लेटफार्म निर्माणं कृतवन्तः। मूडल्स मध्ये अपि भवन्तः किञ्चित् किमपि योगदानं दातुं प्रयत्नं कुर्वन्तु। फ्लिप्ड क्लासरूम इत्यस्य अनिवार्यरूपेण प्रयोगं भवन्तः कर्तुं प्रभवन्ति। ट्रेडिशनल क्लासरूम विथ टेक्नोलॉजिकल इंप्रूवमेंट इज नेसेसरी। अंतिमे एतदेव वाक्यं वदामि, यद्यपि भवन्तः ट्रेडिशनल क्लासरूम मध्ये पाठयन्ति तथापि टेक्नोलॉजी इत्यस्य प्रयोगं कुर्वन्तु, नूतनतया किमपि निर्धारणं कर्तुं शक्नुवन्ति इति उक्त्वा विरमामि। यद्यपि अत्र विभिन्नम् इतोपि बहु किमपि वक्तव्यमस्ति, तथापि समयाभावात् 4:00 जातमित्यतः समापयामि। अवसरं प्रदत्तवद्भ्यः सर्वेभ्यः अपि प्रणामाः। अत्र एतावत्पर्यन्तं श्रद्धया श्रुतवन्तः छात्राः, तेभ्यः अपि सर्वेभ्यः अत्यन्तं धन्यवादाः।